നമസ്കാരം ഓം നശിവ ചാനലിലേക്ക് സ്വാഗതം നാളെ വിനായക ചതുർത്ഥിയാണ് സർവ്വ വിഘ്നുകൾ അകറ്റുന്ന വിഘ്നനാശക സ്തോത്രമാണ് എല്ലാവരും ജപിക്കാൻ ശ്രമിക്കുക കേൾക്കാൻ ശ്രമിക്കുക ഗണേശായ നമസ്തുഭ്യം ധനം നമസ്തുവ്യം വിഘ്നാശായ सर्वसिद्धिं प्रदेहि मे गजवक्त्राय वीराय शूर्पकर्णाय वास्वदे विघ्नं नाशाय मे देव स्थिरां लक्ष्मीं प्रयच्छ मे एकदन्दाय शान्दाय वक्रतुण्डाय श्रीमदे बालचन्द्राय धनं दान्यं च देहि मे महाकायाय दीर्घाय सूर्यकोडिप्रभाय च विघ्नं संहर मे देव सर्वकारेषु सर्वदा शक्तिसम्पन्नदेवाय भक्तवाञ्चिदसिद्धये प्रार्थनां शृणु मे देव त्वं मे भवदनप्रदा नमस्ते गणनादाय सृष्टिस्थितिलयोल्पवा त्वयि भक्तिं परां देहि बलं लक्ष्मीमभिस्थिरां गणेशाय नमस्तुभ्यं वक्रतुण्डाय वाग्मिने सर्वविघ्नहरं श्रेष्ठां सम्पत्तिं चाशूयच्च च मे सिद्धिबुद्धिप्रदातारं सर्वमङ्गलकारकं वन्देहं सर्वमैश्वर्यं सर्वसौख्यं प्रयच्छ मे हेकदन्दाय शान्दाय वक्रतुण्डाय श्रीमदे बालचन्द्राय धनं दान्यं च देहि मे महाकायाय दीर्घाय सूर्यकोडिप्रभाय च विघ्नं संहर मे देव सर्वकारेषु सर्वदा